स्तोत्र भक्तामर प्रणतमूलिमणिप्रभाण मुद्योतकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां या संस्कृता सकलवाङ्मयतत्त्वबोधा उद्बुद्धबुद्धिपटुभिः सुरलोकनाथे स्तोत्रे जगत्कृतये चित्तहरेरुदारे स्तोषैकिलाहमपि तं प्रथमं जिनेन्द्रं बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्येषमसुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रं को वा तरीतुमलमम्बुनिधिं भुजाभ्यां सोऽहं तथापि तव भक्तिवशान् मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नावेति किं निजशिशुपरिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासताम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां यत्कोकिलखिलमधु मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतु त्वत्संसवेन भवसन्ततिसन्निबद्धं पापं क्षणाच्छयमुपेति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारं मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावा चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलधृतिमुपेति ननूदबिन्दु आसां तव स्तवनमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभेव पद्माकरेषु जलजानि विकासभाञ्जी नान्यद्भुतं भुवनभूषणभूतनाथ भूतेर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इयनात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षु पीत्वा पयश्च शिखरः दुधिदुग्धसिन्धु क्षारं जलं जलनिधिरसितुं क इच्छेत् येषान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवने खललामभूत तावन्त एव खलु तिप्यणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति वक्त्रं क्व ते सुरनरोरगनेत्रहारि नियशेषनिर्जितजगत्कृतयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रिता श्रीजगदीश्वरनाथमेकं कस्ता निवारयति सञ्चरतो यथेष्टं चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिः निर्तं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुताचलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्षिततेलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपो परस्वमसिनाथ जगत्प्रकाश नासं कदाचिदुपि यासि नराहुगम्य स्पष्टीकरोषि सहसा युगपच्चगन्ति नाम्बोधरोदरनिरुद्धमहाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ति
विद्योदया जगदपूर्वशशाङ्कबिम्बं किं शर्वरेषु शशिनानि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमासु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरे जलभारनम्रे ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजोस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काचशकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव द्रष्टा द्रष्टेषु येषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्य कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यसुतं त्वदुपमं जननी प्रसूता सर्वादिशो दधति पानि सहस्ररश्मि प्राच्येव दिग्जनयति स्फुरदंशुजालं त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसा पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्य शिव शिवपदस्य मुनीन्द्रपन्था त्वामव्ययं विगुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमेश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्त बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीरशिवमार्गविधे विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमः श्रीभुवनार्तिहराय नाथ तुभ्यं नमः श्रीतितलामलभूषणाय तुभ्यं नमः श्रीजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषे स्वं संश्रितो निर्वकाशतया मुनीश दोषैरुपात विविधाश्रयजातगर्वे स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि उच्चैरशोकतरुसंश्रितमन्मयूख मा भाति रूपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं रवेरिव पयोधरपार्श्ववर्ति सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुकनकावदातं बिम्बं वियद्विलसदंशुलतावितानं तुङ्गोदयाद्रिशिरसीव सहस्ररश्मे प्रकुन्दावदातचलचामरचारुशोभं विभ्राजते तव वपुकलद्रुतकान्तम् उद्यच्छ शाङ्कशुचिनिर्जरवारिधार मुच्चेस्तटं सुरगिरेरिव शातकुम्भं छत्रत्रयं तव विभाति शशाङ्ककान्तान् मुच्चेस्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकर जालविवृद्धशोभं प्रख्यापय श्रीजगतः परमेश्वरत्वं गम्भीरताररवपूरितदिग्विभाग श्रीलोके लोकशुभसङ्गमभूतिदक्ष सद्धर्मराज जयघोषण घोषक सन् खेदुन्दुभिध्वनति ते यशस प्रवादि मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्या दिवा पतति ते वचसां ततिर्वा शुम्भत्प्रभावलय भूरि विभाविभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरनिरन्तर भूरि सङ्ख्या दीप्त्या जयत्यपि निशामपि सोमसौम्यां स्वर्गापवर्गगममार्गविमार्गणेष्ठ सद्धर्मतत्त्वकथने कपटु श्रीलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभावपरिणामगुणे प्रयोज्य उन्निद्रहेमत नवपङ्कजपुञ्जकान्ति पर्युल्लसन्नखमयूखशिखाभिरामो पादोपदानि तव यत्र जिनेन्द्रदत्त
पद्मानि तत्र विबुधा परिकल्पयन्ति इत्थं यथा तव विभूतिरभुजिनेन्द्र धर्मोपदेशन विधो न तथा परस्य यादृक्प्रभा दिनकृतः प्रतान्धकारा तादृक् कुतो ग्रहगणस्य विकासिनोऽपि शच्योत्तन्मदा विलविलोलकपोलमूल मत्तभ्रमद्भ्रमरनाद विवृद्धकोपम् ऐरावताभमिवमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां भिन्नेव कुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफलप्रखरभूषितभूमिभाग बद्धक्रमक्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितं ते कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्यशेषं रक्तेषणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेण निरस्तशङ्क स्वन्नामनागदमनीरदियस्य पुंसः वल्गतुरङ्गगजगर्जितभीमनाद माजो बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनाथम् इवाशुभिधामुपेति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोध भीमे युद्धे जयं विजितदुर्जयजेयपक्षा त्वत्पादपङ्कजवनाशयिणो लभन्ते अम्भोनिधोषुभितभीषणनक्रचक्र पाठीनपीठबदुल्वडवाडवाग्नो रङ्गतरङ्गशिखरस्थितियानपात्रा स्त्रासं विहाय भवतः स्मरणात् व्रजन्ति उद्भूतभीषणजलोधरभारभुग्ना शोच्यां दशामुपगताश्रितजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा आपादकण्ठमरुशङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिग्रष्टजङ्गा त्वन्नाममन्त्रमनिशं मनुजा स्मरन्त सद्य स्वयं विगतबन्धभया भवन्ति मत्तद्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थं तस्याशुनाशमुपयाति भयं विएव यस्तावकंस्तवमिमं मतिमानधीते स्तोत्रस्रजं तव जिनेन्द्रगुणे निबद्धां भक्त्या मया विविधवर्णविचित्रपुष्पां धत्ते जनो इह कण्ठगतामजस्रं तं मानतुङ्गमवशासमुपेति लक्ष्मी इति श्रीमान्तुङ्गाचार्यविरचित आदिनाथस्तोत्रं भक्तामस्तोत्रम्। ॐ ह्रीं नमः। जय जिनेन्द्र।